नमस्कार। संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हम कर्मणि प्रयोग का अभ्यास कर रहे थे। इस पाठ में भी उसी विषय का अनुवर्तन करेंगे। नमस्कारः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। पूर्वतन पाठे वयं कर्मणि प्रयोग सम्बन्धे बहून् अंशान् ज्ञातवन्तः। क्रियापदस्य रूपं कथं भवति, कर्मपदं कस्यां विभक्तौ तिष्ठति, एतत् सर्वं ज्ञातवन्तः। भवद्भिः लक्षितं स्यात् तेषु सर्वेषु उदाहरणेषु कर्मपदं पुल्लिङ्गं वा स्त्रीलिङ्गं वा नपुंसकलिङ्गं वा भवतु, परन्तु सर्वदा एकवचनान्तमेव आसीत् कर्मपदम्। इदानीं तादृशानि उदाहरणानि पुनः स्मरामः। यथा छात्रः विद्यालयं गच्छति, छात्रेण विद्यालयः गम्यते। मूर्खेण निन्दा न क्रियते। सज्जनेन ग्रन्थः पठ्यते। कृष्णेन श्लोकः पठ्यते। कृष्णेन गीतं गीयते। कृष्णेन कविता रच्यते। इत्येतेषु उदाहरणेषु कर्मपदम् एकवचनान्तमेव अस्ति, परन्तु कर्मणि वाक्येषु सर्वदा कर्मपदम् एकवचनान्तमेव भवेदिति नियमः नास्ति। कर्मपदम् अकस्मात् द्विवचनरूपेण अस्ति इति चिन्तयन्तु, तदा क्रियापदस्य रूपं कथं भवति? तद्विषये वयम् इदानीं किञ्चिदिव विश्लेषणं कुर्मः। अत्र वाक्यद्वयमस्ति। कर्मपदं प्रथमे वाक्ये गीते द्विवचनान्तमस्ति। एवमेव द्वितीयवाक्ये कर्मपदं पुस्तके कर्मपदं द्विवचनान्तमस्ति। यदा कर्मणि वाक्ये कर्मपदं द्विवचनान्तं भवति, तदा क्रियापदमपि द्विवचनान्तमेव तिष्ठति। उदाहरणे गीते इति द्विवचनान्तं, तदर्थं गीयेते इति क्रियापदमपि द्विवचनान्तमेव अस्ति। तथैव द्वितीयवाक्ये पुस्तके इति द्विवचनं, तदर्थं पठ्येते इति क्रियापदमपि द्विवचनान्तमेव अस्ति। अतः नियमः, यदि कर्मपदं द्विवचने तर्हि क्रियापदमपि द्विवचने। यथा गीते गीयेते, पुस्तके पठ्येते। एवमेव वयं बहूनि वाक्यानि वक्तुं शक्नुमः। यथा आञ्जनेयेन फले खाद्येते, यात्रिणा नगरे गम्येते, वनितया पुष्पे धार्येते, लतया फले स्वीक्रियेते, मूर्खेण पुस्तके न पठ्येते। इत्येवं बहुविधानि वाक्यानि वयमपि वक्तुं शक्नुमः। भवती वदति वा? वदतु। भगिन्या वस्त्रे क्रियेते। उत्तमम्। मया कङ्कणे धार्येते। उत्तमम्। त्वया वस्त्रे दीयेते। दीयेते। पुनः वदतु। त्वया वस्त्रे दीयेते। अस्माभिः पीठे स्थाप्येते। रामेण भोजनार्थं पर्णे स्थाप्येते। तेन चित्रे प्रदर्श्यते। गोविन्देन गृहे
विक्रियेते गीतया पुराणे पठ्येते मया नेत्रे मार्ज्येते रजकेन फेनके आनीयते सुदर्शनेन द्वारे उद्घाट्येते कविना काव्ये क्रियेते एतेषु सर्वेषु वाक्येषु भवन्तः लक्षितवन्तः स्युः कर्मपदं नपुंसकलिङ्गं द्विवचने च इति। कर्मणि प्रयोग में कर्म प्रधान होता है, क्रियापद कर्म का अनुसरण करता है। कर्म पद यदि एक वचनांत होता है तो क्रियापद भी एक वचनांत होता है। अभी तक आपने जो उदाहरण देखा उनमें नपुंसकलिंग के द्विवचन के रूप कर्मपद के रूप में थे। इदानीं वाक्यद्वयं लिखामि। तत्र कर्मपदं पुल्लिङ्गं भवति, द्विवचनान्तं च भवति। तादृशं वाक्यद्वयं लिखामि। एवं अत्र वाक्यद्वयमस्ति। नागेन्द्रेण दन्तौ प्रदर्श्येते, गणेशेन मोदकौ खाद्येते। दन्तौ कर्मपदं द्विवचनान्तं, प्रदर्श्येते इति द्विवचनान्ते एव भवति। मोदकौ कर्मपदं द्विवचनान्तं पुल्लिङ्गरूपं, क्रियापदमपि द्विवचनान्तमेव। अत्र द्वौ अपि कर्म शब्दौ पुल्लिङ्गे स्तः। भवन्तः एतादृशानि वाक्यानि बहूनि वक्तुं शक्नुवन्ति एव। यथा मया विदेशौ गम्येते, तेन दीपौ ज्वाल्येते, एतेन वृक्षौ दृश्येते, दुष्टेन बालकौ ताड्येते। एतादृशानि वाक्यानि इदानीं भवन्तः वदन्तु। भवान् एकं वदतु। मया हस्तौ प्रदर्श्येते उत्तमम्। मया कर्णौ दृश्येते, गोविन्देन दन्तौ प्रदर्श्येते। मात्रा शिशु गृह्येते भवता संशयो परिह्रियेते उत्तमम्। मूर्खेण शिलाखण्डौ क्षिप्येते पंडितेन शिष्यौ पठ्येते पाठ्येते वदतु। पंडितेन शिष्यौ पाठ्येते उत्तमम्। कर्मकरेण स्मृतौ आनीयेते उत्तमम्। अधिकारिण चोरौ दण्ड्येते उत्तमम्। पथिकेन पादौ प्रक्षाल्येते उत्तमम्। दार्शनिकेन बालकौ प्रेर्येते उत्तमम्। मया हारौ ध्रियेते, मूषिकेन ग्रन्थौ नाश्येते। इदानीम् उक्तेषु उदाहरणेषु सर्वत्र कर्मपदं पुल्लिङ्गं तथा द्विवचनान्तं च आसीत्। पुल्लिंग शब्द के द्विवचन के रूप इन वाक्यों में कर्म पद के रूप में थे। इदानीं कर्मपदं स्त्रीलिङ्गं भवति, द्विवचनान्तं च भवति। तादृशानि उदाहरणानि परिशीलयामः।
मया पत्रिके पठ्येते पत्रिके इति कर्मपदं स्त्रीलिंगं द्विवचनान्तं च अस्ति तदर्थं पठ्येते इति क्रियापदमपि द्विवचनान्तम् अस्ति द्वितीये वाक्ये वार्ते इति कर्मपदं स्त्रीलिंगं द्विवचनान्तं च अस्ति तदर्थम् उच्येते इति क्रियापदमपि द्विवचनान्तम् अस्ति अतः वाक्यं तेन वार्ते उच्येते एतादृशानि वाक्यानि भवन्तः बहूनि वक्तुं शक्नुवन्ति यथा चोरेण पेटिके उद्घाट्येते बालकेन पत्रिके पठ्येते मया लेखन्यौ क्रियेते तेन सूची आनीयेते यजमानेन सूच्यौ आनीयेते सर्पेण जिह्वे प्रदर्श्येते पित्रा पुत्र्यौ पाल्येते एतादृशानि वाक्यानि भवन्तः वदन्ति वा तर्हि भवती वदतु प्राचार्येण छात्रे निन्देते उत्तमम् मम सख्या शाटिके क्रियेते उत्तमम् भवान् वदतु प्रेक्षकेन नर्तक्यौ दृश्येते उत्तमम् कृषिकारेण धेनुः पाल्येते गगने सौदामिन्यो दृश्येते भक्तेन देवौ नम्येते शिशुना होलिके खाद्येते उत्तमम् भवती वदतु मात्रा भट्टो उपायनी क्रियेते भवती वदतु उद्यानपालकेन लते आरोप्येते उत्तमम् भवान् वदतु वैद्येन विलिगे नीयेते उत्तमम् मया रोटिके खाद्येते उत्तमम् भवन्तः उत्तमानि उदाहरणानि उक्तवन्तः आकारांत और ईकारांत स्त्रीलिंग शब्द के द्विवचन के रूप इन वाक्यों में कर्म पद के रूप में उपयुक्त किए गए थे। अग्रिमं विषयं स्वीकुर्मः इदानीं कर्मपदं बहुवचनान्तं भवति यथा अत्र त्रीणि वाक्यानि सन्ति कर्मपदं प्रथमे वाक्ये बहुवचनान्तं पुल्लिङ्गं द्वितीये वाक्ये पत्रिकाः इति कर्मपदं बहुवचनान्तं स्त्रीलिङ्गं तृतीये वाक्ये पुस्तकानि इति बहुवचनान्तं नपुंसकलिङ्गम् अत्र कर्मपदानि बहुवचनान्तानि सन्ति तदर्थं क्रियापदानि अपि बहुवचनान्तानि सन्ति तेन बालकाः ताड्यन्ते एतेन पत्रिकाः पठ्यन्ते मया पुस्तकानि प्रदर्श्यन्ते एतादृशानि वाक्यानि वयं सम्यक् ज्ञातवन्तः एवञ्च कर्मणि प्रयोगे कर्मपदेन सह क्रियापदस्य सम्बन्धः भवति यदि कर्मपदं बहुवचनान्तम् अस्ति तर्हि क्रियापदमपि बहुवचनान्तं भवति यदि कर्मपदम् एकवचनान्तम् अस्ति तर्हि क्रियापदमपि एकवचनान्तम् यदि कर्मपदं द्विवचनान्तं भवति तर्हि क्रियापदमपि द्विवचनान्तं भवति एवं सम्बन्धः सम्यक् अवगन्तव्यः
ज्ञातं वा? कर्मणि प्रयोग में कर्म पद बहुवचनांत होता है तो क्रियापद भी बहुवचनांत ही होगा। यह भी आपने जान लिया। इसके बारे में और भी अभ्यास हम अगले पाठ में करेंगे। शतेषु जायते शूरः सहस्रेषु च पंडितः शतेषु जायते शूरः सहस्रेषु च पंडितः वक्ता शतसहस्रेषु वक्ता शतसहस्रेषु दाता भवति वानवान् दाता भवति वानवान् शतेषु जायते शूरः सहस्रेषु च पंडितः वक्ता शतसहस्रेषु दाता भवति वानवान् दाता भवति वानवान् एतस्मिन् सुभाषिते सुभाषितकारः दातॄणां विरलतां प्रकटितवान् अस्ति। 100 जनानां मध्ये कश्चन एकः शूरः जायेत। 1,000 जनानां मध्ये कदाचित् एकः पंडितः उपलभ्येत। 1,00,000 जनानां मध्ये कदाचित् एकः उत्तमः वाग्मी संभवेत्। परन्तु तावतामपि मध्ये एकः अपि दाता भवति वा न वा इति विकल्पपूर्वक प्रश्नद्वारा सुभाषितकारः दाता कदाचित् न लभ्येत इति संदेहं प्रकटितवान् अस्ति। सुभाषित का अर्थ 100 व्यक्तियों में एक शूर पैदा होता है और 1000 व्यक्तियों में एक पंडित पैदा होता है। 100,000 व्यक्तियों में एक वक्ता पैदा होता है, लेकिन इतने व्यक्तियों में एक दाता मिले न मिले निश्चित नहीं है। अर्थात इस संसार में एक दाता का मिलना बहुत ही दुर्लभ होता है। वयम् इदानीम् एकां कथां शृणुमः। कृष्णचन्द्रः नामकः एकः आसीत्। सः धनवान् रूपवान् च आसीत्। सः सम्पद्युक्तः। तस्य पत्नी सुन्दरी गुणवती च। उत्तमः सन्तानः, समृद्धा सम्पत्। एतत् सर्वमपि दैवेन तेन प्राप्तमासीत्। तथापि तस्य एका चिन्ता आसीत्। सः सर्वदा चिन्तयति स्म, दैवेन यद्यपि एतत् सर्वमपि दत्तमस्ति, परन्तु यदि मम भाग्यं क्षीणं भवति तर्हि एतत् सर्वं नष्टं भवेत्। एतत् सर्वं शाश्वतरीत्या मया सह कथं तिष्ठेत्? यदि एतत् सर्वम् अपगच्छति अहं कथं जीवेयम्? अतः सः सर्वदा चिन्तयति, यत् पश्यति अथवा यं पश्यति सः चिन्तयति, एतस्मिन् जन्मनि केवलं न आगामि जन्मनि अपि
मदीयमेव भविष्यति वा सः मदीयः एव भविष्यति वा इत्येवं सदा चिन्तयति स्म। एवं चिन्तामग्नस्य सतः तस्य निद्रा अपि अपगता, भोजनमपि न रोचते, एवं जीवनम् अशान्तं जातं। कदाचित् शान्त्यर्थं सः देवालयं गतवान्। तत्र प्रवचनकारः वदति स्म, इन्द्रादयः देवाः अमृतपानं कृत्वा शाश्वताः जाताः, सुखमयं जीवनं प्राप्तवन्तः इति। एतद्वाक्यं कृष्णचन्द्रस्य कर्णयोः पतितं। सः चिन्तितवान्, अहमपि यदि अमृतपानं करोमि, मत् कुटुम्बजनाः अपि यदि अमृतपानं कुर्वन्ति, वयमपि अमराः भवामः, अस्माकं जीवनमपि शाश्वतं भवति इति। अतः सः निर्णीतवान्, अहमपि इन्द्रदर्शनार्थं तपः करोमि इति। सः अनन्तरदिने एव वनं प्रस्थितवानेव। कुत्रचित् अरण्ये महत् तपः आरब्धवान्। इन्द्रः सन्तुष्टः जातः। सः पूर्णम् अमृतं घटेन आदाय कृष्णचन्द्राय दत्तवान्। उक्तवान् च, भोः कृष्णचन्द्र, एतस्मिन् अमृतम् अस्ति, आतृप्ति अमृतपानं कृत्वा भवान् शाश्वतः भवतु, भवदीयाः अपि शाश्वताः भवन्तु इति। इन्द्रः अन्ते अन्यदपि एकं वचनमुक्तवान्, एतं घटं कदापि भूतले न स्थापयतु इति। कृष्णचन्द्रः घटं स्वीकृत्य प्रस्थितवान्। वनमध्ये तेन शौचशङ्का प्राप्ता। तदा पात्रं कुत्र स्थापयामि इति चिन्तयन् आसीत्। दूरे कश्चन दरिद्रः दृष्टः। एषः तस्य समीपं गत्वा किञ्चित् दुरालोचनमपि कृतवान्। घटं निर्धनाय यच्छन् उक्तवान्, अत्र विषम् अस्ति, एतत् पात्रम् अधः न स्थापनीयम्, अहम् अत्रैव सरोवरे स्नानादिकं कृत्वा आगमिष्यामि इत्युक्त्वा सः गतवान्। एषः दरिद्रः कीदृशः? सः आहारार्थमपि अत्यन्तं कष्टम् अनुभवति स्म। एषु दिनेषु उदरपीडा अपि तस्य आसीत्। एतेषाम् औषधोपचारं कर्तुं धनमपि तस्य समीपे नासीत्। एतत् कारणतः सः चिन्तितवान्, मम एतस्मिन् प्रपञ्चे जीवनं दुस्साध्यम्, अहं मरणमेव प्राप्नोमि इति चिन्तयन् विषस्य अन्वेषणार्थमेव वनम् आगतवान्। तस्य भाग्येन सः विषपात्रमेव इदानीं प्राप्तवान् अस्ति। अतः सः झटिति तत् पीतवानेव। जानन्ति, तद् अमृतपात्रमासीत्। अमृतं पीतवतः तस्य जीवनं समृद्धं जातम्। अहो दैवस्य चिन्तनगतिः अनूह्य। यः मरणं प्राप्तुम् इष्टवान् तस्य अमृतं प्राप्तम्, यः अमृतत्वं प्राप्तुम् इष्टवान् तस्य मर्त्यजीवनमेव सञ्जातम्। कथायाः अर्थः ज्ञातः खलु? धन्यवादः। नमो नमः। इसी के साथ अब यह पाठ यही समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए